Namaste, devotees. Wealth, that is, money, is the basic need of every human being. Mother Goddess Lakshmi is the giver of wealth. So, today let's listen to Dharmadhar Lakshmi Mantra. This mantra is very powerful. By listening to this mantra, mind will be purified from negative thoughts and sampatti, that is, wealth, will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. धर्माधारे नमस्तुभ्यं नमः सम्पत्तिदायिनी। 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 धर्माधारे नमस्तुभ्यं नमः सम्पत्तिदायिनी।